साई प्रणवाकाराय नमः। ॐ अकारो विष्णुरूपञ्च उकारो ब्रह्मरूपकम्। मकारो भर्गरूपञ्च सर्पमोङ्काररूपकम्। ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं चैव ओङ्काराय नमो नमः। ॐ अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारमूर्तये ब्रह्मणे नमः। ॐ अनन्तनामधेयाय सर्वाकारविधायिने समस्तमन्त्रवाच्याय विश्वैकपतये नमः। ॐ विश्वानदेव सवितदुरिताय परासुव यद्भद्रं तन्नासुव। ॐ श्री साईनाथ परब्रह्मणे नमः। ॐ प्रत्यक्षदैवं प्रतिबन्धनाशनं सत्यस्वरूपं सकलार्तिनाशं सौख्यप्रदं शान्तमनोज्ञरूपं साईनाथं सद्गुरुं चरणं नमामि। ॐ भक्तानां भक्तिमतां शुभप्रदं मुक्तिप्रदं भक्तमनोहरम् विभुं ज्ञानसुशीलरूपिणी साईनाथं सद्गुरुं चरणं नमामि। ॐ कारुण्यमूर्ति करुणायताक्षं करामभ्यर्थितदासवर्गं कामादि षड्वर्गजितं वरेण्यं साईनाथं सद्गुरुं चरणं नमामि। ॐ वेदान्तवेद्य विमलान्तरङ्गं ध्यानादिरूढं रवसेव्य सद्गुरुं त्यागिन् महल्सापति सेविताङ्घ्रं साईनाथं सद्गुरुं चरणं नमामि। ॐ पत्रिग्रामे जातं वरशिरिडीग्रामनिवासं श्रीवेङ्कटेशमहर्षिशिष्यं शङ्करं शुभकरं भक्तिमता साईनाथं सद्गुरुं चरणं नमामि। साईनाथं सद्गुरुं चरणं नमामि। परमं पवित्रं बाबा विभूतिं परमं विचित्रं लीलाविभूतिं परमार्थ इष्टार्थ मोक्षप्रदातं बाबा विभूतिं इदमाश्रयामि। साई बाबा विभूतिं मनसा स्मरामि। ॐ श्री साई प्रणवाकाराय नमः। ॐ अकारो विष्णुरूपञ्च उकारो ब्रह्मरूपकम्। मकारो भर्गरूपञ्च सर्पमोङ्काररूपकम्। ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं चैव ओङ्काराय नमो नमः। ॐ अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारमूर्तये ब्रह्मणे नमः। ॐ अनन्तनामधेयाय सर्वाकारविधायिने समस्तमन्त्रवाच्याय विश्वैकपतये नमः। ॐ विश्वानदेव सवितदुरिताय परासुव यद्भद्रं तन्नासुव। ॐ श्री साईनाथ परब्रह्मणे नमः। ॐ प्रत्यक्षदैवं प्रतिबन्धनाशनं सत्यस्वरूपं सकलार्तिनाशं सौख्यप्रदं शान्तमनोज्ञरूपं साईनाथं सद्गुरुं चरणं नमामि। ॐ भक्तानां भक्तिमतां शुभप्रदं मुक्तिप्रदं भक्तमनोहरम् विभुं ज्ञानसुशीलरूपिणी साईनाथं सद्गुरुं चरणं नमामि। ॐ कारुण्यमूर्ति करुणायताक्षं करामभ्यर्थितदासवर्गं कामादि षड्वर्गजितं वरेण्यं साईनाथं सद्गुरुं चरणं नमामि। ॐ वेदान्तवेद्य विमलान्तरङ्गं ध्यानादिरूढं रवसेव्य सद्गुरुं त्यागिन् महल्सापति सेविताङ्घ्रं साईनाथं सद्गुरुं चरणं नमामि। ॐ पत्रिग्रामे जातं वरशिरिडीग्रामनिवासं श्रीवेङ्कटेशमहर्षिशिष्यं शङ्करं शुभकरं भक्तिमता साईनाथं सद्गुरुं चरणं नमामि। साईनाथं सद्गुरुं चरणं नमामि। परमं पवित्रं बाबा विभूतिं परमं विचित्रं लीलाविभूतिं परमार्थ इष्टार्थ मोक्षप्रदातं बाबा विभूतिं इदमाश्रयामि। साई बाबा विभूतिं मनसा स्मरामि। ॐ श्री साई प्रणवाकाराय नमः। ॐ अकारो विष्णुरूपञ्च उकारो ब्रह्मरूपकम्। मकारो भर्गरूपञ्च सर्पमोङ्काररूपकम्। ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं चैव ओङ्काराय नमो नमः। ॐ अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारमूर्तये ब्रह्मणे नमः। ॐ अनन्तनामधेयाय सर्वाकारविधायिने समस्तमन्त्रवाच्याय विश्वैकपतये नमः। ॐ विश्वानदेव सवितदुरिताय परासुव यद्भद्रं तन्नासुव। ॐ श्री साईनाथ परब्रह्मणे नमः। ॐ प्रत्यक्षदैवं प्रतिबन्धनाशनं सत्यस्वरूपं सकलार्तिनाशम् सौख्यप्रदं शान्तमनोज्ञरूपं साईनाथं सद्गुरुं चरणं नमामि। ॐ भक्तानां भक्तिमतां शुभप्रदं मुक्तिप्रदं भक्तमनोहरम् विभुं ज्ञानसुशीलरूपिणी साईनाथं सद्गुरुं चरणं नमामि। ॐ कारुण्यमूर्ति करुणायताक्षं करामभ्यर्थितदासवर्गं कामादि षड्वर्गजितं वरेण्यं साईनाथं सद्गुरुं चरणं नमामि। ॐ वेदान्तवेद्य विमलान्तरङ्गं ध्यानादिरूढं रवसेव्य सद्गुरुं त्यागिन् महल्सापति सेविताङ्घ्रं साईनाथं सद्गुरुं चरणं नमामि। ॐ पत्रिग्रामे जातं वरशिरिडीग्रामनिवासं श्रीवेङ्कटेशमहर्षिशिष्यं शङ्करं शुभकरं भक्तिमता साईनाथं सद्गुरुं चरणं नमामि। साईनाथं सद्गुरुं चरणं नमामि। परमं पवित्रं बाबा विभूतिं परमं विचित्रं लीलाविभूतिं परमार्थ इष्टार्थ मोक्षप्रदातं बाबा विभूतिम् इदमाश्रयामि। साई बाबा विभूतिं मनसा स्मरामि। ॐ श्री साई प्रणवाकाराय नमः। ॐ अकारो विष्णुरूपं च उकारो ब्रह्मरूपकम् मकारो भर्गरूपं च सर्पमोङ्काररूपकम् ओङ्कारबिन्दुसंयुक्तं नित्यं ध्यायन्ति योगिनः। कामदं मोक्षदं चैव। ओङ्काराय नमो नमः। ॐ अचिन्त्यव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधारमूर्तये ब्रह्मणे नमः। ॐ अनन्तनामधेयाय सर्वाकारविधायिने समस्तमन्त्रवाच्याय विश्वैकपतये नमः। ॐ विश्वानदेव सवितदुरिताय परासुव यद्भद्रं तन्नासुव। ॐ श्री साईनाथ परब्रह्मणे नमः। ॐ प्रत्यक्षदैवं प्रतिबन्धनाशनं सत्यस्वरूपं सकलार्तिनाशम् सौख्यप्रदं शान्तमनोज्ञरूपं साईनाथं सद्गुरुं चरणं नमामि। ॐ भक्तानां भक्तिमतां शुभप्रदं मुक्तिप्रदं भक्तमनोहरम् विभुं ज्ञानसुशीलरूपिणी साईनाथं सद्गुरुं चरणं नमामि। ॐ कारुण्यमूर्ति करुणायताक्षं करामभ्यर्थितदासवर्गं कामादि षड्वर्गजितं वरेण्यं साईनाथं सद्गुरुं चरणं नमामि। ॐ वेदान्तवेद्य विमलान्तरङ्गं ध्यानादिरूढं रवसेव्य सद्गुरुं त्यागिन् महल्सापति सेविताङ्घ्रं साईनाथं सद्गुरुं चरणं नमामि। ॐ पत्रिग्रामे जातं वरशिरिडीग्रामनिवासं श्रीवेङ्कटेशमहर्षिशिष्यं शङ्करं शुभकरं भक्तिमता साईनाथं सद्गुरुं चरणं नमामि। साईनाथं सद्गुरुं चरणं नमामि। परमं पवित्रं बाबा विभूतिं परमं विचित्रं लीलाविभूतिं परमार्थ इष्टार्थ मोक्षप्रदातं बाबा विभूतिम् इदमाश्रयामि। साई बाबा विभूतिं मनसा स्मरामि।